ततो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं जाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतो रणं उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो श्रुगुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमंगलमांगल्यं सर्वपापप्रणाशनं चिंताशोकप्रशमना मयूर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिहवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः नरो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्ण सदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा महिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये
त्वयै लोकसाक्षिणी नासाय क्लेश वैभूतं तथैव सृजति प्रभुः प्रायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु कविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेज नष्टो को भवत्तरा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम सर्वयत्नेन महतावधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृशमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो तुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयम् सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तम् देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति भवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः ललो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्ति
कीर्तिमान सुवर्ण सदृशो भानुः सुवर्ण रेता दिवाकरः हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान तिमिरोन्मथन शंभु सप्ताष्टमार्ताण्डां सुमान हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः पादपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नाशाय केशवैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु ब्रवीत् प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महातेजा नष्टसो धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्या शुचिर् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत्नेन
महतावधे तस्य द्रुतो भवत् अधरविवद निरीक्ष रामं मुदितमानः परमं प्रहृषमाणः निशीचरपति संशयं विदित्वा सुरगणमध्य गतोत्सर्वरेति ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतो रणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् देवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिहवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पादपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सु
सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय भग्नये विश्वकर्मणे नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः प्रायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु कविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेज नष्टसो धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत् न महतावधे तस्य द्रुतो भवत् अधरविवद निरीक्ष रामं मुदितमानः परमं प्रहृषमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतो सर्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिहवस्तिभिः
ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः नलो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्ण सदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पादपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेजा नष्टशोको भव
राघवः प्रयतात्मवान् आदित्यं प्रेक्ष जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागमन् सर्वयत्नेन महता वधे तस्य धृतो भवत् अधरविवद निरीक्ष रामं मुदितमानः परमं प्रहृशमानः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतो रणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयम् सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनामुत्तमं रश्मिमन्तं समुद्यन्तम् देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः ननु वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः।
वीराय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तांडाय नमो नमः। ब्रह्मे सानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे। नासाय त्येष वैभूतं तथैव सृजति प्रभुः। गायत्येष तपत्येष पश्यत्येष गभस्तिभिः। येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु ब्रवीत् प्रभुः। येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव। पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम्। एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एव मुक्त्या तदागस्तो जगाम च यथागतम्। ये तच्छत्वा महादेजा नष्टशोको भवत्तरा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान्। त्रिराचम्य शुचिद् भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन्। सर्वयत्नेन महता वधे तस्य द्रुतोऽभवत्। अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृशमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्य गतोत्सर्वरेति। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो तुष्ट्या युद्धाय समुपस्थितम्। दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम्। उपागम्य हविद्राम मगस्त्यो भगवान् ऋषिः। राम राम सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम्। जयावहं जपे नित्यमक्षयं परमं शुभं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। शोक प्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं। पूजयस्व विवस्वन्तं
भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिह वस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः ननु वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्ण सदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो मधु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारण मधिपो नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नासाय त्येष वैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि
अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एव मुक्त्या तदादस्तो जगाम च यथागतम्। एतच्छत्वा महादेजा नष्टशोको भवत्तरा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष जप्त्यातु परं हर्षमवाप्तनवान्। त्रिराचम्य शुचिद् भूत्वा धनुराधाय वीर्यवान्। रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागमन्। सर्वयत्नेन महता वधे तस्य द्रुतो भवत्। अधरविवद निवीक्ष रामं मुदितमानः परमं प्रहृषमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्यगतो सर्वरेति। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितम्। दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम्। उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो सुगुह्यं सनातनम्। येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम्। जयावहं जपे नित्यमक्षयं परमं शुभम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतम्। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पातिहवस्तिभिः। एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः। नरो वसवः सान्ध्या अश्विनौ मारुतो मनुः। वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान्। सुवर्ण सदृशो भानुः सुवर्णरेता दिवाकरः। हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान्। हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः। अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेधि रुक्मजु सामपारगः। घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः। पातपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। रविर्विशो महातेजो रक्तः सर्वभवोद्भवः। नक्षत्र ग्रहतारणा मधिपो विश्वभावनः। तेजसामपि तेज
पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः गायत्येश तपत्येश पश्यत्येश गभस्तिभिः येश सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु ब्रवीत् प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेज नष्टो धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्या शुचिद् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागमन् सर्वयत् न महतावधे तस्य द्रुतो भवत् अधरविवद निरीक्ष रामं मुदितमानः परमं प्रहृषमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति